श्री शिवसहस्रनाम स्तोत्रम्। शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। ॐ स्थिरः स्थाणु प्रभु भीमं प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणा यक्ष सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः शमशानवासी भगवान् खचरो गोचरोर्दनः अविवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रपच्छन्न सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालो अन्तर्हित आत्मा प्रसादो हर्यगर्धभिः पवित्रं च महाश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतु ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगवाणार्पणो नगः महातपा घोरतपा अदिनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठः उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासा काम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलूधरो धन्वी बाणहस्तः कपालवान् असनी शतघ्नी खड्गी पट्टिसी चायुधी महान् शुभ्रहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्रश्च उदग्रो विनतास्तथा दीघ्रश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्दपि ऊर्ध्वरेत्वा ऊर्ध्वलिङ्ग ऊर्ध्वश्वायी नभस्थलः त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभुः अहश्चरो नक्तचरस्तिग्मन्युः सर्ववर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च अर्धचन्द्राम्बरावृतः कालयोगी महानाद सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गति नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपापासो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो हतन्द्रियः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यस्तथा तेजोपहारी बलः मुदितो अर्थोजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः नन्यग्रोधरूपो
नन्यग्रोधो वृक्षकर्णस्थितिर्विभु श्रुतीक्ष्णदशन्ननश्चैव महाकायो महानना विश्वक्षेणो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्व सहायकर्मकालवेत् विष्णु प्रसादितो यज्ञः समुद्रो बडवामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालवेत् ज्योतिषां नयनं सिद्धं सर्वविग्रह एव च शिखे मुण्डे जटे ज्वाली मूर्तिजो मूर्धन्यो बली वेणवी पणवी ताली खली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुशरणो हिरण्यकवचोद्भव मेढ्रजो बलचारी च महीचारीस्तुस्तथा सर्वतुर्यनिनादी च सर्वात्योद्यपरिग्रह व्यालरूपो गुणावासी गुहो माली तरङ्गवेत् त्रिदस्त्रिकालधि कर्म सर्वबन्धवमोचनः बन्धनस्तु सुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दुर्वासा सर्वसाधुनिषेविता प्रशस्कन्दनो विभायज्ञो अतुल्यो यज्ञभागवेत् सर्ववासः सर्वचारी दुर्वासा वासवो मरा हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः लोहिताक्षो महायक्षस् विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहली सर्वकामदा सर्वकालप्रसादाश्च शुबलो बलरूपधृक् सर्वकामवरश्चैव सर्वदा सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवंसखगः रौद्ररूपो सुरादित्यो बहुरश्मिषु वर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकर मुनिरात्मनिरालोकः शम्भगश्चैव सहस्रदा पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो हयस्वथो अर्थकरो यश वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवेत् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दनिर्दित्यकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो योगावः बीजाध्यक्षो बीजकर्ता अध्यायात्मनुगतो बल इतिहासः संकल्पश्च गौतमो अथ निशाकर दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्छक्रु एव च नीतिर्ह्यनीतिं शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो अथ त्वमित्रजेत् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः विषणः शङ्करो नित्य
वर्चस्वी धूम्रकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निर्वग्रः स्वस्तिदं स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महागश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायसा महामूर्धा महामात्रो महानेत्रो निशालयः महातङ्को महाकर्णो महोषष्टश्च महाहनु महानाशो महाकम्बुर्महाग्रीवशंसानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोषष्टस् महामायः पयोनिधिः महादन्तो महादृष्टो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रयतो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनि वृक्षकारो वृक्षकेतुर्नलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षशमास्य ऋक्सहस्रापिमितेक्षण यजूपादुभुजो गुह्य प्रकाशो जङ्गमस्तथा अमोघार्धः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः कनकच्छविः नाभिर्नन्दिकरो भाव पुष्करस्तपति स्थिरः द्वादशस्त्रासनाश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः शगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रीशुक्लसम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्तो विश्वकर्ममतिर्वर विशालशाखास्ताम्रगोष्ठो जम्बुजाजलसुनिश्चिलः कपिलः कपिलः शुक्लः आयुष्यैव परोपरः गन्धर्वो यदितिस्ताक्ष्यं सुविज्ञेयः सुसारदः परस्वधायुधो देवो यनुकारी शुबान्धवः तुम्बग्वीणो महाक्रोधः ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो यनन्दिति शर्वाङ्गरूपो मायावी सुहृदो हनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः सयज्ञारी सकामारिर्महाद्रष्टो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करो घनः अमरेशो महादेवो विश्वदेवासुरारिः अहिर्बुध्न्यो नीलाभ्यश्च चेकितानो हविस्तथा अजैकपाश्च कापाली त्रिशङ्कुजितशिव धन्वन्तरी धूम्रकेतुः स्कन्दो वैष्णवस्तथा धाता शक्रश्च विष्णुश्च मित्रत्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुर्यमा सविता रवि उसङ्गुश्च विधाता च माधाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावः पद्मनाभो महागर्वश्चक्रवक्रो नीलो नलः बलवाश्चोपशान्तश्च पुराणा पुण्यचञ्चुरुई कुरु कर्ता कुरु वासी कुरु भूतो कुरु गुणो सदः सर्वसंयोदर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः शुकांसक्त सत्सत्त्वसरत्नवित् कैलासगिरिवासी च हिमवद्रीगिरिसंशयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छन्दः सारग्रीवो महाजत्रुर्ललोलश्च महोषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादा सिंहद्रष्टा सिंहवः सिंहवाहनः प्रभावात्मा जगत्कालस्तथा लोकहितस्तरुः सारगो नवचक्राङ्गः
केतुमालीशभावनः भूतालयो भूतपतिर्होरामन्त्रनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघसंयतो ह्यस्व भोजनः प्राणधारकः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपाली गोपतिर्गामो गोचर्मः वसनो हरिः हिरण्यबाहुश्च तथा गुहापालप्रवेशिनां प्रकृष्टारिमहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःशक्तो रतिर्नर महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नेकसानुचरश्चल आवेदनील आदेशः सर्वगन्धसुखावः तोरणस्तारणो वातः परिधिपतिखेचर संयोगो वर्धनो वृद्ध अतिवृद्धो गुणाधिक नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्णवः आषाढस्य सुषाढश्च ध्रुवो अर्थहिरणो हर वपुर्रावर्तनो मानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अध्यक्षश्च रथो योगी च सर्वयोगी महाबलः सामामानयो सामामानस्तीर्थदेवो महारथ निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानवित् मूलं विशालो ह्यत्मृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधिरोहोश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वदः न्यायन्निवर्णपर्णपादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशिहर्षुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदय त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधर विन्दुर्विसर्गसुमुखः सरः सर्वायुधः सः निवेदनः सुखाजातः शृङ्गधारो महाधनुः गन्धपाली च भगवानुत् उत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः शकलः सर्वलोचनः तालस्तालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्णवः हर्यक्षः ककुभो वज्री शतजिह्वा सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं तिक्कुमन्त्रं कनिष्ठं कृष्णपिङ्गलः ब्रह्मदण्डर्विनिर्माता शतग्निपापशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गर्भस्त्री ब्रह्मकृद्वर्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिक्मतेजा स्वयंभुजः ऊर्ध्वगात्मा पशुपतिर्वातरङ्हा मनोजवः चन्दनी पद्मनालग्र सुरभ्योतरणो नरः कर्णिकार महास्त्रग्वे नीलमौली पिनाकधृत् उमापतिरुमाकान्तो जह्नवीधृतमाधवः वरो वराहो वरदो वरेण्यसुमहास्वनः महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः पीपात्मा परमात्मा च प्रयतात्मा प्रधानदृक् सर्वपार्श्वमुखश्चत्रो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोब्रश्वेश्वरः साध्यर्षिर्वसुरादित्यो विवाश्वान् सवितामृतः व्यासः सर्गः सुसक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः साङ्ख्यं समापनः कालाकाष्ठालवामात्रा मुहूर्ताः शभाषणः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाध्यस्तु निर्गमं
सद्यवक्तं वक्तव्यं पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं हृदनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणी देवातिदेवो देवर्षि देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मा उसम्भवः उद्भीतिविक्रमो वैद्यो विरजो निरजोऽमरः इष्टो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो अग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः संयुक्तः शोभनो वज्री प्रशानां प्रभवोऽव्ययः गुहाकान्तो निजं सर्गः पवित्रं सर्वपावनः शृङ्गे शृङ्गप्रियो बभ्रु राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्।